देवो न शुभमातनोतु दशधा निर्वर्तयन् भूमिकां रङ्गे धामनि लब्धनिर्भररसैर् अध्यक्षितो भावुकैः यद्भावेषु पृथग्विधेष्वनुगुणान् भावान् स्वयं बिभ्रति यद्धर्मैरिह धर्मिणी विहरते नानाकृतिर्नायिका। भासकृतस्य प्रतिमानाटकस्य अंकत्रयं वयम् अद्राक्ष्म। तत्र श्रीरामस्य वनगमनं यावत् कथा वर्णिता। तृतीये अंके च भरतस्य अयोध्यायाम् आगमनं, राजप्रतिमानां दर्शनं, दशरथमरणस्य विज्ञानं, ततः सः कथं मातरं द्रक्ष्यति, मातरि दोषम् आरोपयति इति सर्वमपि वयं दृष्टवन्तः। तत्र भरतः मात्रा प्रार्थितं राज्यम् अनपेक्षमाणः श्रीरामं निवर्तयितुं दण्डकारण्यं प्रस्थितः इति च कथा कथिता। ततः भरतः महता सैन्येन मातृभिश्च सह अत्र आगतः दण्डकारण्यम् इति कथा अस्माभिः ऊहनीया। एतदनन्तरं यत् प्रवृत्तं तत् चतुर्थे अंके दृश्यते, तदेव अद्य वयं पश्यामः। चतुर्थाङ्कस्य आदौ प्रवेशकः अस्ति। द्वे चेट्यौ विजया इति एका, नन्दनिका इति एका, एते परस्परं संभाषेते। तत्र सर्वे जनाः अतीव खिन्नाः श्रीरामस्य वनगमनेन इति। भरतः एवं श्रीरामं निवर्तयितुम् अरण्यं प्रस्थितः इति च कथा तत्र प्रवेशके ज्ञायते। तत्र विजया वदति, हलानन्दिनिके भण भण अद्य कौसल्यापुरोगैः सर्वैरन्तःपुरैः प्रतिभागेऽहं द्रष्टुं गतैः तत्र किल भर्तृदारको भरतो दुष्टः अहं च मदभागा द्वारे स्थिता इति। तत्र अला दृष्टो अस्माभिः कौतूहलेन भर्तृदारको भरतः भट्टिनी कुमारेण किं भणिता। भट्टिनी इति शब्देन कैकेयी कथ्यते। कैकेयी किं कुमारेण कथिता इति प्रश्नः। उत्तरं ददाति नन्दनिका, किं भणितम् अवलोकितमपि नेच्छति कुमारः। भणनस्य कथनस्य विषयः आस्तां नाम तां पुनः अवलोकितुमपि सः न इच्छति। अहो अत्याहितं राज्यलुब्धया भर्तृतारकस्य रामस्य राज्य विभ्रष्टं कुर्वती आत्मनः कुर्वत्या आत्मनः वैधव्यम् आदिष्टम्। तत्र रामस्य वनप्रेषणेन
कैकेय्याः किं फलं जातम् इति चेत् वैधव्यमेव आपतितम्। एतदेव तया प्रार्थितम् अभूत्, अतः अत्याहितम् इति वदति। लोकोऽपि विनाशं गमितः निर्घृणा खलु भट्टिनी। अस्माकं राज्ञी कैकेयी निर्घृणा, निष्कृपा, निष्करुणा इत्यर्थः। पापकं कृतं हला शृणु प्रकृतिभिः आनीतम् अभिषेकं विसृज्य रामतपोवनं गतः कुमारः। कुमारो भरतः रामतपोवनमेव गतः, अभिषेकः मम मास्तु इति कृत्वा। अतः सविषादं वदति, अपोऽहम् एवं गतः कुमारः नन्दिनिके ये हि आवां भट्टिनीं पश्यावः इति ते उभे निष्क्रान्ते। इदानीं भरतः सुमन्त्रेण रथेन नीतः दण्डकारण्यं प्रविष्टः। दण्डकारण्ये रामतपोवनसमीपं गतः इति अस्माभिः ज्ञातव्यम्। अन्या कथा तत्र रामायणे कथिता, अत्र न पुनः कथिता। गुहेन साकं तस्य सम्भाषणम् इत्यादिकं किमपि अत्र नास्ति। भरतः रामतपोवनसमीपे आगतः इति अस्माभिः चिन्तनीयं। तदनन्तरं किं प्रवृत्तं, सुमन्त्रेण साकं सः किम् अवादीत् इत्येव अत्र कथ्यते। भरतः वदति, स्वर्गं गते नरपतौ सुकृतानुयात्रे पौराश्रुपातसलिलैः अनुगम्यमानः द्रष्टुं प्रयामि अकृपणेषु तपोवनेषु रामाभिधानमपरं जगतः शशाङ्कम्। रामाभिधानः अस्मिन् जगति द्वितीयः चन्द्रः। रामः इति अभिधानं नाम वर्तते, किन्तु सः जगतः शशाङ्क एव, द्वितीयः शशाङ्कः। अतः तम् आनेतुम् अहं गच्छामि इति, द्रष्टुं गच्छामि। अकृपणेषु तपोवनेषु इति वदति। तपोवनानि अतीव सम्पन्नानि वर्तन्ते। किमर्थमिति चेत् रामः तत्र आगतः। रामागमनेन तपोवनानि अकृपणानि सञ्जातानि। पौराश्रुपात सलिलैः अनुगम्यमानः इति वदति। न केवलं भरतस्य चिन्ता, अपि तु सर्वेषाम् अयोध्या पौराणामपि तादृशी चिन्ता वर्तते। अतः पौराश्रुपात सलिलैः अनुस्रियमाणः अहं तत्र गच्छामि। तदा भरतं दृष्ट्वा सुमन्त्रः एवं स्वयं चिन्तयति, दैत्येन्द्रमानवथनस्य नृपस्य पुत्रो यज्ञोपयुक्तविभवस्य नृपस्य पौत्रः भ्राता पितुः प्रियकरस्य जगत्प्रियस्य रामस्य रामसदृशेन पथा प्रयाति। कीदृशः भरतः? दैत्येन्द्रमानवथनस्य नृपस्य पुत्रः। दैत्येन्द्राः राक्षसेन्द्राः, राक्षसनायकाः। यदा इन्द्रेण सह राक्षसानां युद्धम् अभवत्, तदा दशरथः स्वर्गं गत्वा इन्द्राय साहाय्यं दत्त्वा दैत्यानां गर्वं मथनाति स्म। अतः दैत्येन्द्रमानमथनः इति अस्य दशरथस्य नाम। दैत्येन्द्रमानमथनस्य नृपस्य पुत्रः अयं भरतः, दशरथस्य पुत्रः। यज्ञोपयुक्त विभवस्य नृपस्य पौत्रः। अजः यज्ञार्थं स्वं विभवं, स्वम् ऐश्वर्यं, समस्तं भाग्यमपि तत्र विनियुक्तवान्। तादृशस्य अयं पौत्रः अजमहाराजस्य। पितुः
प्रियकरस्य जगत्प्रियस्य रामस्य भ्राता, भरतस्य अयं विशेषः, रामस्य भ्राता। रामसदृशेन पथा प्रयाति। रामः यथा उदात्तं पन्थाम् आश्रितवान्, तादृशमेव उदात्तं पन्थान् आश्रित्य भरतः अपि आगच्छति। रामः श्रेयान् वा भरतः श्रेयान् वा इति गणयितुमपि कष्टम्। एकस्मात् अन्यः उदात्ततरः दृश्यते। रामः पितुः वचनम् अनुसृत्य राज्यं त्यक्त्वा जगाम, किन्तु भरताय स्वयं राज्यम् आगतम्। आङ्ग्लभाषायां कथयन्ति, इट् वास् आफर्ड टू हिम इन ए सिल्वर प्लेटर इति, तथा राज्यम् आगतम्। तादृशं राज्यमपि त्यक्त्वा अयं गतवान्। अतः अयम् उदात्ततरः। रामस्य तु निर्बन्धः आसीत्, कैकेय्याः वरस्य अनुसारेण राज्यं दातव्यमेव आसीत्, अतः त्यक्त्वा गतः। किन्तु अस्य राज्यं स्वयम् आगतम्। यदि भरतः स्वीकरिष्यत् तर्हि न कोऽपि तम् अनिन्दिष्यत्, तथापि सः त्यक्त्वा गतः। अतः जगत्प्रियस्य रामस्य रामसदृशेन पथा प्रयाति। ताता इति सुमन्त्रं पितृसदृशं मत्वा वदति। ताता कुमार एवस्मि, क्व तत्र भवान् ममार्यो रामः। एकमेव वचनं तस्य, रामः क्वास्ति, रामः क्वास्ति, रामं द्रष्टुमिच्छामि इति। क्व तत्र भवान् ममार्यो रामः, क्वासौ महाराजस्य प्रतिनिधिः। अहं महाराजस्य दशरथस्य प्रतिनिधिः नास्मि, उत्तराधिकारी राम एव। सः क्व वर्तते, क्व सन्निदर्शनं सारवतां बलवतां श्रेष्ठं निदर्शनम् अत्युत्तमः दृष्टान्तः रामः, सः क्व वर्तते। क्वासौ प्रत्यादेशो राज्यलुब्धाय कैकेय्याः, प्रत्यादेशः निराकृतिः इति। यस्य बलेन अन्यत् सर्वं निराक्रियते तत् प्रत्यादेशशब्देन कथ्यते। अतः इयं तु राज्यलुब्ध अल्पस्य राज्यस्य कृते भर्तुः क्षेमं, रामस्य क्षेमं, सीतायाः स्थितिं सर्वमपि अगणयित्वा राज्यं ययाचे। अतः राज्यलुब्धायाः स्याः प्रत्यादेशः इव। पतत् पात्रं यशसः सर्वस्याः कीर्तेः पात्रीभूतः भाजनीभूतः रामः वर्तते। क्वासौ नरपतेः पुत्रः, यद्यपि अहमपि तस्य शरीरे जातः पुत्रः, किन्तु सदृशः पुत्रः राम एव। क्वासौ सः वर्तते। क्वासौ सत्यम् अनुव्रतः, सत्यसन्धः इति वाल्मीकिना कथितम्। तादृशः सत्यसन्धः क्व वर्तते। मम मातुः प्रियं कर्तुम् येन लक्ष्मीर्विसर्जिता, तमहं द्रष्टुमिच्छामि दैवतं परमं मम। इतः अधिका भक्तिः अन्यत्र क्व लभ्यते। मम मातुः प्रियं कर्तुं, कैकेय्याः प्रियं कर्तुं, येन लक्ष्मीः राज्यलक्ष्मीः स्वेच्छया विसर्जिता, तम् अहं द्रष्टुमिच्छामि। सः मम परमं दैवतं, श्रेष्ठं दैवतं राम एव इति। कुमार, एतस्मिन् आश्रमपदे, अत्रैव आश्रमे वर्तते श्रीरामः। अत्र रामश्च सीता च लक्ष्मणश्च महायशाः, सत्यं शीलं च भक्तिश्च येषु विग्रहवत् स्थिता। रामः वर्तते अत्रैव। रामे
सत्यम विग्रहवत् स्थितम, सत्यमेव विग्रह रूपेण मूर्ति रूपेण रामः स्थितः। सीता च शीलम् इति, स्त्रियाः अत्युत्कृष्टः गुणः शीलम्, तादृशं शीलमेव मूर्तित्वं स्वीकृत्य अत्र स्थिता इति प्रतिभाति। शीलम् एवं लक्ष्मणस्य भ्रातृभक्तिः रामभक्तिः, अतः सत्यं शीलं च भक्तिश्च येषु विग्रहवत् स्थिता अत्र ते त्रयोपि भवन्ति। तेन हि स्थाप्यतां रथः यदा ज्ञापयत्यायुष्मान् तथा करोति। रथात् अवतीर्य भरतः वदति, सूत एकान्ते विश्रामय अश्वान्। अश्वाः अयोध्यातः दण्डकारण्यपर्यन्तं तावत् दूरं रथम् आनीतवन्तः, तेषां श्रमः भवति, अतः एकान्ते तान् विश्रामय यदा ज्ञापयत्यायुष्मान् इति सूतः निष्क्रान्तः, सुमन्त्रः निष्क्रान्तः, सूतः निष्क्रान्तः, सुमन्त्रः अन्यः। भरतः, भोस्तात निवेद्यतां निवेद्यतां, भरतः आगतः इति रामाय निवेद्यतां विज्ञाप्यतां। कुमार किमिति निवेद्यते, कैः शब्दैः तव आगमनम् अहं रामं ज्ञापयामि। राज्यलुब्धायाः कैकेय्याः पुत्रो भरतः प्राप्तः इति निवेद्यते। तत्र भरतस्य मनसि स एव अंशः पुनः पुनः स्फुरति। मम मात्रा राज्यस्य कारणात् रामाय द्रोहः कृतः, एवं न कर्तव्यमासीत् इत्येव तस्य मनसि वर्तते। अतः मम दोषः प्रथमं निवेद्यताम्। राज्यलुब्धायाः कैकेय्याः सुतः तादृशः नीचः अत्र आगतः इति निवेद्यताम्। कुमार अलं गुरुजन अपवादम् अभिधातुम्। एवं कथ्यते चेत् कैकेय्याः राज्यलुब्धायाः कैकेय्याः पुत्रः इति गुरुजनदोषः कथितः, तथा न कर्तव्यम्। गुरुजन अपवादम् अभिधातुम् अलम् एवं न वक्तव्यम्। सुष्ठु न न्याय्यं परदोषम् अभिधातुम्। एतत् सत्यमेव, सम्यक् त्वया सम्यक् उक्तम्। मातुः दोषः न वक्तव्यः, अतः तेन हि उच्यताम् इक्ष्वाकुकुलन्यङ्गभूतो भरतो दर्शनम् इच्छति इति। इक्ष्वाकुकुलस्य कलङ्कभूतः तादृशः भरतः आगतः अत्र, सः रामस्य दर्शनम् इच्छति इति विज्ञाप्यताम्। कुमार नाहमेवं वक्तुं समर्थः, त्वं तु वदसि एवं वक्तव्यमिति, किन्तु इक्ष्वाकुकुलस्य कलङ्कः अयं भरतः इति वक्तुम् अहं नेच्छामि, एवं वक्तुम् अहं न शक्नोमि, न शक्तः। अथ पुनः भरतः प्राप्तः इति ब्रूयाम्, तावद् वदामि। न न नाम केवलम् अभिधीयमानम् अकृतप्रायश्चित्तमेव मे प्रतिभाति। भरतः आगतः इति सामान्यरूपेण कथ्यते चेत् भरतेन यत् पापं कृतं तस्य प्रायश्चित्तं कर्तुं सः नेच्छति इति सूचयति। अतः तादृशं प्रायश्चित्तं ज्ञापयितुं कैकेय्याः पुत्रः
इक्ष्वाकुकुलस्य कलङ्कभूतः इत्येव कथ्यताम्। तदनन्तरं चिन्तयति किमर्थं मम आगमनम् अन्येन सूचनीयम्। यदा राजानः भवन्ति, श्रेष्ठाः व्यक्तयः भवन्ति, तदा एतादृशाः महात्मानः आगताः इति सूचना युज्यते। किन्तु अहम् एतादृशः पापी आगतः, एवं स्थिते अन्येन किमर्थं निवेदनीयम्, अहमेव निवेदयामि। किं ब्रह्मज्ञानामपि परेषां निवेदनं क्रियते, परेण निवेदनं क्रियते। अत्युत्तमानां साधूनां सन्यासिनां राज्ञां परेण निवेदनं क्रियते इति सम्प्रदायः। किन्तु अहं ब्रह्मज्ञसदृशः, ब्राह्मणं हन्ति इति ब्रह्मज्ञः, तादृशः अहं। मम निवेदनम् अन्यैः किमर्थं कर्तव्यम्, अहमेव निवेदयामि। तस्मात् तिष्ठतु तातः, अहमेव निवेदयिष्ये। भो भोः निवेद्यतां निवेद्यतां तत्र भवते पितृवचनकराय राघवाय। श्रीरामः पितुः वचनं पालयितुं राज्यं त्यक्त्वा अरण्यम् आगतवान्। तादृशः श्रेष्ठः, तस्मै इदं निवेद्यतां, पितृवचनकराय राघवाय इदं निवेद्यतां। निर्घृणश्च कृतघ्नश्च प्राकृतः प्रियसाहसः भक्तिमान् आगतः कश्चित् कथं तिष्ठतु यातु। अहम् एतादृशः आगतः, मम दोषः एवं वर्तन्ते। निर्घृणः अहम्, निष्कृपः, निर्दयः, निर्घृणश्च, कृतघ्नः, कृतान् हन्ति इति कृतघ्नः, कृतघ्नश्च, प्राकृतः, विद्यारहितः, प्राकृतः, प्रियसाहसः। एतावत् कृत्वा राज्याय ज्येष्ठभ्रातरं वनाय प्रेष्य पुनः तं द्रष्टुम् आगच्छति इति चेत् कीदृशं साहसमिदं। साहसप्रियः, प्रियसाहसः। किन्तु एतन्निवेदय, भक्तिमान् आगतः कश्चित्। रामे मम भक्तिः अचञ्चला वर्तते। तादृशः आगतः। यद्यपि 4 दोषाः सन्ति, तेषां दोषाणां मार्जनाय भक्तिमान्। अतः क्षमया रामः मां द्रष्टुम् इच्छति वा न वा। भक्तिमान् आगतः कश्चित् कथं तिष्ठतु यातु वा। तं तादृशं मां वनं प्रेषितवन्तं भरतं द्रष्टुं नेच्छामि इति रामः वदति चेत् तदा गन्तव्यम्। अस्तु तिष्ठतु अहं पश्यामि इति वदति चेत् अहं स्थास्यामि। कथं तिष्ठतु यातु। ततः प्रविशति रामः सीतालक्ष्मणाभ्यां। प्रविशति चेत् तत्र रङ्गे दृश्यते इत्यर्थः। आकर्ण्य सहर्षिन् सौमित्रे किं शृणोषि। अयि विदेहराजपुत्री त्वमपि शृणोषि। तत्र शब्दः श्रूयते। निर्घृणश्च कृतघ्नश्च प्राकृतः प्रियसाहसः भक्तिमान् आगतः कश्चित् कथं तिष्ठतु यातु इति भरतस्य ध्वनिः श्रूयते। सौमित्रे किं शृणोषि। अयि विदेहराजपुत्री त्वमपि शृणोषि। सीतामपि पृच्छति। श्रीमद् रामायणे तु भरतागमनवेलायां दूरादेव वृक्षमारुह्य लक्ष्मणः तं पश्यति। सः
भरतः अस्मान् हन्तुम् आगतः इति धनुः बाणाश्च सिद्धीकृत्य रामाय निवेदयति। रामः तं समाधत्ते, एवं न कर्तव्यं, सः आगच्छतु इति कथा तत्र वर्तते। अत्र तु तत्सर्वं न कथितम्, अपि तु भरतः तत्र आगतः, राम एव प्रथमं श्रुतवान् भरतस्य ध्वनिं, लक्ष्मणं च सीतां च उक्तवान् इति। त्वमपि शृणोषि। कस्यासौ सदृशतरः स्वरः पितुर्मे गाम्भीर्यात् परिभवतीव मेघनादं यः कुर्वन् मम हृदयस्य बन्धुशङ्कां सस्नेहः श्रुतिपथमिष्टतः प्रविष्टः। मम पितुः स्वर इव गम्भीरः अयं स्वरः। कस्य अयं स्वरः? कस्यासौ सदृशतरः स्वरः पितुर्मे गाम्भीर्यात् मेघनादं परिभवति वा। वृष्टिकाले मेघः ध्वनति, तस्य नादः श्रूयते खलु, तादृशनादः अस्य स्वरस्य तमपि परिभवति वा। यः कुर्वन् मम हृदयस्य बन्धुशङ्कां, स्वरमात्रेण श्रवणमात्रेण मया ज्ञायते मम हृदयस्य कश्चन बन्धुः आगतः। बन्धुशङ्कां सस्नेहः श्रुतिपथम् इष्टतः प्रविष्टः अयं ध्वनिः। कस्यायं? लक्ष्मणः वदति, आर्य ममापि खल्वेष स्वरसंयोगो बन्धुजन बहुमानम् आवहति। अत्र लक्ष्मणस्य पात्रम् अतीव विभिन्नं। रामायणे यादृशं लक्ष्मणं वयं पश्यामः, तस्मात् अयं भिन्नः। तत्र सदा कोपिष्ठः, रामविषये तस्य भक्तिः, अन्ये सर्वेपि हन्तव्याः इत्यपि सिद्धो भवति, किन्तु अत्र तथा न। बन्धुजन बहुमानम् आवहति। एष हि घनस्पष्टो धीरः समद वृषभस्निग्धमधुरः कलः कंठे वक्षसि अनुपात संचार रभसः यथास्थानं प्राप्य स्फुटकर्ण नानाक्षरतया चतुर्णां वर्णानाम् अभयमिव दातुं व्यवसितः। भरतस्य कंठनाद एव एतादृशं विशिष्टं प्रभावं दर्शयति। अत्र भासस्य वाणी विषये कीदृशं ज्ञानमासीत् इति स्पष्टं ज्ञायते। महात्मनः महानुभावस्य स्वरः कीदृशः भवति इति चेत् घनः स्पष्टः धीरः समद वृषभस्निग्धमधुरः। तत्र यः वृषभः वर्तते तस्य स्वरः यथा तथा स्निग्धमधुरः, स्नेहयुक्तः स्निग्धः, श्रवणाय हितदः मधुरः। अतः स्निग्धमधुरः अयं। कलः, कलशब्देन अव्यक्तमधुरत्वं ज्ञायते। तत्र यदा शब्दाः स्पष्टतः न श्रूयन्ते दूरस्य कारणात्, तदानीमपि तत्र माधुर्यं वर्तते। कलः कंठे वक्षसि अनुपहत संचार रभसः। इदं विज्ञानं। मनुष्यस्य कंठनादः कथम् उत्पद्यते इति चेत् आदौ वक्षसि,
आत्मा बुद्ध्या समेत्यार्थान् मनोयुक्ते विवक्षया मनः कायाग्निमाहन्ति सप्रेरयति मारुतम्। सः उरसि प्रथमम् उत्पद्यते, अतः वक्षसि वक्षसि उरसि, ततः कंठे कंठे वक्षसि अनुपहत संचार रभसः, तस्य संचार रभसः अव्याहतः वर्तते। गंगा प्रवाहवत् निष्कंटकं निर्विघ्नं अनर्गलं प्रवहति, अतः अनुपहत संचार रभसः। यथा स्थानं प्राप्य स्फुटकर्ण नानाक्षरतया, यदा अक्षरम् उत्पद्यते मनुष्यस्य मुखे तदा तस्य तस्य अक्षरस्य विशिष्टं स्थानं भवति। अकुह विसर्जनीयानां कंठः, इचुयशानां तालु इत्यादि स्थानानि वर्तन्ते। तस्मिन्नेव स्थाने तेन अक्षरेण भवितव्यम्। यथा स्थानं प्राप्य तत्र करणानि भवन्ति। तालु, ओष्ठः, कंठः इत्यादि मुखे स्थानानि भवन्ति तस्य तस्य अक्षरस्य। तेषां स्थानानां करणानि भवन्ति। इदानीं तकार एव उच्चार्यते, मूर्ध्नि इदमक्षरम् उत्पद्यते, किन्तु तत्र अल्पप्राणः करणं वा महाप्राणः करणं वा इति तादृशकरणभेदेन अन्यदक्षरं भवति। अतः एतानि करणानि च सूचयति। यथा स्थानं प्राप्य स्फुटकर्ण नानाक्षरतया, एतादृशात् कारणात् अयं कंठनाद एव चतुर्णां वर्णानाम् अभयमेव दातुं व्यवसितः। तत्र ब्रह्म क्षत्रिय वैश्य शूद्राणां चतुर्णाम् अपि वर्णानाम् अभयं ददातीव वर्तते स्वरः। चतुर्णां वर्णानाम् अभयमिव दातुं व्यवसितः एषः कंठः इति वदति लक्ष्मणः। सर्वथा नायम् अबान्धवस्य स्वरसंयोगः। यदा बन्धुः ब्रवीति, यदा शत्रुः ब्रवीति, यदा तटस्थः ब्रवीति, तदा वैलक्षण्यं वर्तते। श्रवणमात्रेण अहं जानामि अयम् अबान्धवस्य स्वरः न, अपि तु बान्धवस्यैव। नायम् अबान्धवस्य स्वरसंयोगः। किमर्थं? क्लेदयतीव मे हृदयम्। श्रवणमात्रेण मम हृदयम् आर्द्रं भवति, क्लिन्नं भवति। क्लेदयतीव मे हृदयम्। वत्सा लक्ष्मण दृश्यतां तावत् यथा ज्ञापयत्यार्यः इति पुरस्तात् गच्छति। भरतः अये कथं न कश्चित् प्रतिवचनं प्रयच्छति? एतावत्पर्यन्तं तेन न श्रुतं। भरतेन आगच्छतु तिष्ठतु इति सः पृष्टवान्, तस्य उत्तरं न दत्तं। कथं न कश्चित् प्रविशति, प्रतिवचनं प्रयच्छति? किन्नु खलु विज्ञातोऽस्मि कैकेय्याः पुत्रो भरतः प्राप्त इति। ते मां प्रतिवक्तुमपि नेच्छन्ति इति। भरतस्य हृदये तादृशी भावना वर्तते, उत्कटा भावना। मम मात्रा एतादृशं पापं कृतं यत् लोके न कोऽपि माम् इदानीं प्रतिवक्तुम् इच्छति। प्रतिवचनमपि न दत्तं। प्रायशः तैः ज्ञातं कैकेय्याः पुत्रः भरतः अस्ति
इति अतः मौनेन तिष्ठन्ति इति आलोचयति। तदा लक्ष्मणः विलोक्य वदति, अये अयमार्यो रामः, रामभरतयोः तादृशं सादृश्यं, रामः अन्तः आसीत्, अत्र बहिः कथम् आगतः? अयमार्यो राम, न न रूपसादृश्यम्। मुखमनुपमं त्वार्य त्वार्यस्याभं शशाङ्कमनोकरं मम पितृसमं पीनं वक्षः सुरारिशरक्षतं द्युतिपरिवृतस्तेजो राजिर्जगत्प्रियदर्शनो नरपतिरयं देवेन्द्रो वा स्वयं मधुसूदनः। तस्य एवमेव उत्प्रेक्षा भवति। इदं मुखम् अनुपमम् आर्यस्य आभम्, आर्यमुखसदृशमेव अस्य भरतस्य मुखं वर्तते। शशाङ्कमनोहरं, चन्द्रसुन्दरं वर्तते। मम अपि च तस्य वक्षः मम पितृसमं सुरारिशरक्षतं। सुरारयः राक्षसाः, सुराणां परयः शत्रवः। तैः मम पितुः वक्षः बहुधा व्रणितमासीत्, क्षतमासीत्। तादृशमेव अस्य वक्षः विशालं वर्तते, पीनं वर्तते। द्युतिपरिवृतः तेजो राशिः जगत्प्रियदर्शनः नरपतिरयं देवेन्द्रो वा स्वयं मधुसूदनः, स्वयं विष्णुरेव आगतः किं? तादृशः दृश्यते अयम्। ततः सुमन्त्रं पश्यति लक्ष्मणः। सुमन्त्रं दृष्ट्वा अये तातः इति। सुमन्त्रः अपि तं दृष्ट्वा अये कुमारो लक्ष्मणः। भरतः एवं गुरुरयम् आर्य अभिवादये। श्रीमद् रामायणे तु कथाप्रसंगेन ज्ञायते रामात् उत्तरकाले भरतः जातः, तदुत्तरकाले लक्ष्मणशत्रुघ्नौ जातौ इति। अनेन कारणेन भरत एव तत्र जायान्, लक्ष्मणः कनीयान् इति। किन्तु भासस्य नाटके भरतः चिन्तयति अयं मम जायान्, अतः सः अभिवन्दनीयः। इदं परिवर्तनं भासेन कृतम्। गुरुरयम् आर्य अभिवादये इति पादयोः पतति। एह्येहि आयुष्मान् भव इति सुमन्त्रं वीक्ष्य तात कोऽत्र भवान्? किमर्थम् एवं जातं? किमर्थमिति चेत् भरतः दीर्घकालं मातुलगृहे वृषिकः। अतः लक्ष्मणस्य तादृश वयसि तं न दृष्टवान् इति चिन्तयित्वा एतत् वक्तव्यम्। कोऽत्र भवान् इति पृच्छति। कुमार रघोश्चतुर्थोऽयम् अजातृतीयः पितुः प्रकाशस्य तव द्वितीयः यस्यानुजस्त्वं स्वकुलस्य केतोस्तस्यानुजोऽयं भरतः कुमारः। अयं भरतः रघोः चतुर्थः, चतुर्थे सन्ताने जातः। रघोः पुत्रः अजः, अजस्य पुत्रः दशरथः, दशरथस्य पुत्रः भरतः। अतः रघोश्चतुर्थोऽयम् अजात् तृतीयः तव प्रकाशस्य पितुः द्वितीयः यस्य रामस्य त्वम् अनुजः यस्य स्वकुलस्य केतोः रामस्य अनुजः तस्य अनुजः अयम् भरतः कुमारः। लक्ष्मणः अतीव सन्तुष्यति। ये हि इक्ष्वाकुकुमारः एवं स्वागतीकरोति। इक्ष्वाकुकुमारः इक्ष्वाकुवंशे जातः इति।
इक्ष्वाकु कुमार ये ही स्वस्ति आयुष्मान भव। असुर समर रक्षैर वज्र संघष्ट चापय अनुपम बलवीर्यैः स्वैः कुलैस्तुल्यवीर्यः रघुरिव स नरेन्द्रो यज्ञ विश्रांत कोशो भव जगति गुणानां भाजनं भ्राजितानाम् इति आशीर्वादं ददाति लक्ष्मणः भरताय। तत्र यद्यपि रामायणस्य अनुसारेण राम लक्ष्मण भरत शत्रुघ्नानां वयसि तादृशम् अन्तरं नासीदिति प्रतिभाति। एकस्मात् ऊर्ध्वम् अन्यः सञ्जातः इति केवलं क्षणैः भेदः। तथापि यः प्रथमं जातः सः अन्यैः नमस्क्रियते, अन्ये तस्य आशीर्वादं वाञ्छन्ति इति क्रमः तत्र दृश्यते। अतः लक्ष्मणः आशीर्वादं ददाति। असुरसमरदक्षैः स्वैः कुलैः इति स्ववंशे जातैः कीदृशाः अस्मिन् वंशे सूर्यवंशे जाताः इति चेत् असुरसमरदक्षैः असुरैः साकं यत् समरं युद्धं तत्र दक्षाः वज्रसंघृष्टचापैः वज्रम् इन्द्रस्य आयुधं तेन साकं संघर्षं कुर्वन्ति। संघर्षः स्पर्धा। अतः इन्द्रस्य वज्रेण साकं स्पर्धां ये कुर्वन्ति अनुपम बलवीर्यैः अविद्यमाना उपमा येषां तानि अनुपमानि अनुपमानि बलवीर्याणि येषां ते अनुपम बलवीर्याः तैः स्वैः कुलैः तुल्यवीर्यः समानशक्तिः ये पूर्वे अभवन् रघ्वादयः दिलीपादयः तैः तुल्यं वीर्यं तवापि भूयात्। रघुरिव स नरेन्द्रः अस्माकं वंशे पूर्वं जातः यः रघुनामकः नृपः नरेन्द्रः तेन समानः। कथं यज्ञविश्रान्तकोशः रघुः विशिष्टं यज्ञम् अकरोत्। सर्ववेदाः इति तस्य यज्ञस्य नाम। तादृशे यज्ञे कृते राज्ञः समीपे यद्यद् वर्तते तत् सर्वमपि दक्षिणारूपेण देयं, न किमपि अवशेषणीयम्। एवं समस्तमपि भाण्डागारं दत्वा सः रघुः मृण्मयपात्रेषु अन्नं पपाच इति श्रूयते। अतः अत्र उच्यते यज्ञविश्रान्तकोशः। विश्रान्तं विश्राणनं नाम दानम्। अतः यज्ञविश्रान्तकोशः समस्तं कोशमपि सः दानरूपेण दत्तवान्। सैव भव जगति गुणानां भाजनं गुणानां पात्रं भूयाः भ्राजितानां राजितानाम् अनुगृहीतोऽस्मि इति भरतः लक्ष्मणं प्रति वदति। कुमार इह तिष्ठ त्वदागमनम् आर्याय निवेदयामि। आर्याय रामाय निवेदयामि। आर्य अचिरमिदानीम् अभिवादयितुम् इच्छामि, शीघ्रं निवेद्यताम्।
अहं प्रतिपालयितुं न सिद्धः, इदानीमेव अस्मिन् क्षणे एव अभिवादनं कर्तुम् इच्छामि, शीघ्रं निवेद्यताम्। बाढं जयत्वार्यः आर्य अयन्ते दयितो भ्राता भरतो भ्रातृवत्सलः संक्रांतं यत्र ते रूपम् आदर्शैव तिष्ठति। आदर्शः दर्पणः। दर्पणे यथा अस्माकं रूपं पुरस्तात् दृश्यते तथा तव रूपम् अस्मिन् दृश्यते भरते। तादृशः भरतः आगतः। अयन्ते दयितो भ्राता, प्रीतिमान् भ्राता भरतः भ्रातृवत्सलः संक्रांतं यत्र ते रूपम् आदर्श इव तिष्ठति। वत्सा लक्ष्मण किमेवं भरतः प्राप्तः? आर्या अथ किम्? मैथिली भरतावलोकनार्थं विशालीक्रियतां ते चक्षुः। अतीव प्रीत्या पश्यसि मम भ्रातॄन्। भरतदर्शनं कतिपयैः वर्षैः न लब्धं। सः मातुलगृहं गतः, इदानीम् आगतः। तस्य दर्शनाय चक्षुषी विशालया विशालीक्रियतां ते चक्षुः। आर्यपुत्र किं भरतः आगतः? मैथिली अथ किम्? अद्य खल्ववगच्छामि पित्रा मे दुष्करं कृतं कीदृशस्तनयस्नेहो भ्रातृस्नेहोऽयं कीदृशः। मैथिली मम पुत्रस्नेहः कीदृशः भवति इति ज्ञानं नास्ति। रामस्य वा भरतस्य वा लक्ष्मणस्य वा कस्यापि तावत्पर्यन्तं सन्तानः नासीत्। अतः पितृस्नेहः कीदृशः भवति इति अहं न जाने। किन्तु भ्राता आगतः इति भ्रातृस्नेह एव मां तत्र तथा कर्ष्यति। भ्रातृस्नेह एव एतादृशः चेत् पितृस्नेहः कीदृशः स्यात्? शरीरात् उत्पन्नः अयं शिशुः। तस्मात् मां परित्यजता दशरथेन कियत् कष्टमनुभूतं स्यात् इदानीं चिन्तयामि। भ्रातृस्नेह एव एतावत् कालं भरतम् अहं न अद्राक्षम् इदानीं पश्यामि इति मम हृदयम् उन्मीलते। एवं स्थिते पित्रा मां परित्यजता कीदृशम् अनुभूतम् इति। अद्य खल्व अवगच्छामि पित्रा मे दुष्करं कृतम्। अतीव कष्टम् अनुभूतं तेन मां परित्यजता। कीदृशस्तनयस्नेहः? तनये पुत्रे पितुः स्नेहः कीदृशः स्यात्? भ्रातृस्नेहोऽयम् ईदृशः। भ्रातृस्नेहे एव मया एवम् अनुभूयते, किं पितृस्नेहः कीदृशः स्यात्? आर्य किं प्रविशतु कुमारः? वत्सा लक्ष्मण इदमपि तावत् आत्माभिप्रायम् अनुवर्तयितुम् इच्छसि? यदा भ्राता आगतः तदानीमपि किं प्रविशतु इति अनुमतिम् अपेक्षसे? आत्माभिप्रायम् अनुवर्तयितुम् इच्छसि? गच्छ, सत्कृत्य प्रीत्या शीघ्रं प्रवेश्यतां कुमारः। यदाज्ञापयत्यार्यः इति लक्ष्मणः प्रतिष्ठते। रामः पुनः वदति अथवा तिष्ठत्वं, त्वया न गन्तव्यम्। इयं स्वयं गच्छतु मानहेतोर्मातेव भावं तनये निवेश्य तुषारपूर्णोपलपत्रनेत्रा हर्षाश्रमासारम् इवोत्सृजन्ति। इयं सीता स्वयं गच्छतु तमानेतुम्। इयं स्वयं गच्छतु मानहेतु मातेव भावं तनये निवेश्य।
यद्यपि वयसा सीता लक्ष्मण भरत शत्रुघ्नेभ्यः यवीयसी, तथापि भ्रातृजाया अग्रजस्य जाया इति कृत्वा तत्र मातृभावना भावना एव वर्तते। अतः कारणात् मातृभावं वहन्ति इयं सीता स्वयं गच्छतु भरतस्य आनयनाय। इयं स्वयं गच्छतु मानहेतुर्मातेव भावं तनये निवेश्य। तस्याः तस्मिन् क्षणे आनन्दबाष्पाः नयनयोः उत्पद्यन्ते। अतः तां वर्णयति तुषारपूर्णोत्पलपत्रनेत्रा। उत्पल पुष्पं वर्तते, उत्पलपुष्पस्य पत्रेषु आकाशात् तुषारं हिमं पतितं वर्तते। तादृश नेत्रा, तुषार पूर्णोत्पलपत्रनेत्रा हर्षास्त्रम् आसारम् इव उत्सृजन्ति। अस्रम् अश्रु समानम्, अतः हर्षास्त्रं हर्षाश्रूणि इत्यर्थः। आसारः धारा संपात आसारः इति वदन्ति। अतः सततं तादृश आनंद बाष्पान् विसृजन्ति। सीता स्वयं गत्वा भारतम् आनयतु। उत्थाय परिक्रम्य भरतम् अवलोक्य यदार्यपुत्रः आज्ञापयति इत्युक्त्वा उत्तिष्ठति। हम ततस्तां वेलाम् इदानीं निष्क्रान्तः आर्यपुत्रः एव माम् उक्त्वा आर्यपुत्रः पुरस्तात् आगतः किं? तादृशं सादृश्यं वर्तते रामभरतयोः इति अभिप्रायः। नहीं रूपसादृश्यं। सुमन्त्रः अये वधूः, दशरथस्य वधूः सीताय। अये इयम् अत्र भवति जनकराजपुत्री। इदं तत् स्त्रीमयं तेजो जातं क्षेत्रोदरात् हलात् जनकस्य नृपेन्द्रस्य तपसः सन्निदर्शनम्। इदं तत् स्त्रीमयं तेजः, साक्षात् तेजः एव, केवलं स्त्रीरूपेण दृश्यते किन्तु तेजः, स्त्रीमयं तेजः जातं क्षेत्रोदरात् हलात्। हलं नाम लाङ्गूलं। यदा जनकः यज्ञाय क्षेत्रं लाङ्गूलेन कर्षति स्म तदा तत्र सीता दृष्टा इति कथा। अतः क्षेत्र उदरात् हलात् इदं तेजः जातं स्त्रीमयं तेजः। जनकस्य नृपेन्द्रस्य तपसः सन्निदर्शनम्। जनकः कीदृशः तपस्वी, कीदृशं तपः तेन आचरितम् इत्यस्य साक्षीभूतं तेजः सीता एव तत्र साक्षीभूता। अतः जनकस्य नृपेन्द्रस्य तपसः सन्निदर्शनम्। आर्ये अभिवादये भरतोऽहमस्मि। न हि रूपमेव स्वरयोगोऽपि स एव। यथा रामस्य स्वरः तादृश एव स्वरः भरतस्यापि। वत्स चिरं जीव अनुगृहीतोऽस्मि। ये हि वत्स भ्रातृमनोरथं पूरय। त्वां द्रष्टुम् उत्कण्ठते रामः, तव भ्राता त्वां द्रष्टुं त्वाम् आलिङ्गितुम् इच्छति। आगच्छ आगच्छ, तस्य मनोरथं पूरय। प्रविशतु कुमारः। तात इदानीं किं करिष्यसि? पूर्वं सुमन्त्रेण गन्तव्यं वा भरतेन गन्तव्यं वा इति। किं करिष्यसि? त्वमेव अग्रतः गच्छसि किम् इति प्रश्नः। सुमन्त्रः वदति अहं पश्चात् प्रवेक्ष्यामि स्वर्गं याते नराधिपे विदितार्थस्य रामस्य ममैतत् पूर्वदर्शनम्।
तत्र नराधिपः दशरथः स्वर्गं यातः रामस्य विदितार्थस्य रामः एतद् विदितवान् तत्र श्रीमद्रामायणे तु भरतदर्शनानन्तरं संवादानन्तरं किमर्थं राज्यं त्यक्त्वा त्वमत्र आगतोऽसि तत्र राजा कथं वर्तते तस्य राज्ञः क्षेमम् अपालयित्वा किमर्थम् अत्र आगतः इति रामेण पृष्टे सति भरतः एव वदति पिता स्वर्गं यातः इति तदानीमेव रोदितुम् आरभते रामः इति अत्र तथा नास्ति पूर्वमेव रामेण विदितम् इति कथा परिवर्तिता विदितार्थस्य रामस्य मम एतत् पूर्वदर्शनम् अतः पश्चादहम् आगमिष्यामि त्वमेव पुरस्तात् गच्छ एवमस्तु राम उपगम्य आर्या अभिवादये भरतोऽहमस्मि ये ह्येहि इक्ष्वाकुकुमारः स्वस्ति आयुष्मान् भव अतीव सुन्दरः श्लोकः अत्र दृश्यते अतीव सुन्दरं पद्यम् आयुष्मान् भव वक्ष प्रसारय कवाटपुट प्रमाणम् आलिङ्गमां सुविशले सुविपुलेन भुजद्वयेन उन्नामयाननमिदं शरदिन्दुकल्पं प्रह्लादय व्यसनदग्धम् इदं शरीरम् हे भरत कवाटपुट प्रमाणं वक्षः प्रसारय आलिङ्गमां सुविपुलेन भुजद्वयेन भावाः तादृशाः सुन्दराः प्रतिध्वनन्ति उन्नामयाननमिदं शरदिन्दुकल्पम् शरत्कालस्य चन्द्रः यथा सुन्दरः तथा तव आननं तथा तव मुखं वर्तते तत्र भरतः नमस्कारार्थम् अवनतः अतः उन्नावय आननमिदम् उन्नावयाननमिदं शरदिन्दुकल्पं प्रह्लादय व्यसनदग्धम् इदं शरीरम् इति रामः अनुगृहीतोऽस्मि तदा सुमन्त्रः उपेत्य जयत्वायुष्मान् आतात गत्वा पूर्वं स्वसैन्यैः अभिसरिसमये स्वं खं समानैर्विमानैर्विख्यातो यो विमद्ये सस इति बहुशः सासुराणां सुराणां स श्रीमान् त्यक्तदेहो दयितमपि विना स्नेहवन्तं भवन्तं स्वर्गस्थः साम्प्रतं किं रमयति पितृभिः स्वैर्नरेन्द्रैर्नरेन्द्रः इति पितुः विषयम् एवं पृच्छति यः दशरथः पूर्वं स्वसैन्यैः अभिसरिसमये अभिसरिः अभिसरणं तदानीं शत्रूणाम् उपरि आक्रमणम् अभिसरणम् इति कथ्यते अभिसरिसमये खम् आकाशं समानैर्विमानैः देवतानां यादृशानि विमानानि तादृशानि विमानानि आरुह्य विख्यातो यो विमर्दे संघर्षे सस इति बहुशः सासुराणां सुराणाम् असुराश्च सः दशरथः इति परस्परं भाषन्ते स्म सः इति दशरथस्य पराक्रमं दृष्ट्वा ते सुराश्च असुराश्च परस्परं भाषन्ते स्म सश्रीमान् दशरथः त्यक्तदेहः दयितमपि विना स्नेहवन्तं भवन्तं स्वर्गस्थः तव च हे सुमन्त्र तव च मम पितुः दशरथस्य च तावान् स्नेहः आसीत् स्नेहवन्तं भवन्तं त्यक्त्वा स्वर्गं कथं गतः सर्वदा सः गच्छति स्म
देवैः देवानां राक्षसानां च युद्धवेलायामपि त्वया साकं गच्छति स्म। इदानीं तु स्नेहवन्तं भवन्तं विना स्वर्गस्थः किं करोति? स्वर्गस्थः कथं जातः? साम्प्रतं किं रमयति पितृभिः स्वैः नरेन्द्रैः नरेन्द्र। सुमन्त्रः नास्ति। यदा दशरथः अयोध्यायाम् उवास तदा कालं नेतुं सुमन्त्रेण साकं सर्वदा संवादं करोति स्म। इदानीं सुमन्त्रः अत्रैव वर्तते भूमौ, सः स्वर्गं गतः। सः किं करोति? स्ववंशजातैः नरेन्द्रैः साकं सम्भाषणं करोति। किम् रमयति पितृभिः स्वैर्नरेन्द्रैर्नरेन्द्रः। एवं प्रश्नः क्रियते चेत् सुमन्त्रः किम् उत्तरं दद्यात्? नरपतिनिधनं भवत्प्रवासं भरतविषादम् अनाथतां कुलस्य बहुविधम् अनुभूय दुष्प्रसह्यं गुणैव बह्वपराद्धम् आयुषा मे। यदा मनुष्यः दीर्घायुः भवति तस्य दुःखानि अनन्तानि भवन्ति। ये अल्पे वयसि म्रियन्ते तैः तादृशं तावत् दुःखं न द्रष्टव्यं भवति। किन्तु यः दीर्घं जीवति तेन मित्राणां बन्धूनां स्निग्धानां प्रियाणां मरणं द्रष्टव्यं भवति। दीर्घम् आयुरेव अपराधः। मया किं किं दृष्टम् इति सुमन्त्रः वदति। नरपतिनिधनं दशरथस्य मरणं दृष्टं। भवत्प्रवासं रामस्य दण्डकारण्ये गमनं। भरतविषादं भरतः मातुलगृहात् आगत्य विषण्णः अभवत्। सः यदि अहं राजा भविष्यामि, ओ अस्तु मे सिंहासनम् आरोहामि इति वदेत तदन्यथा, किन्तु सः अपि शोकमेव बिभर्ति। कुलस्य अनाथताम्। इदानीं रघुकुलस्य नाथः नास्ति। रामः वने गतः, भरतः राजत्वं नेच्छति, अतः कुलम् अनाथं जातम्। बहुविधम् अनुभूय दुष्प्रसह्यं दुःखम् प्रसोढुम् अशक्यं दुःखम् अनुभूय अहो मम आयुषा बहु अपराधम्। आयुरेव माम् एवं दुःखे निपातयति। यथा उत्तमः गुणः जनं दुःखे निपातयति तथा आयुः मम आयुषा मम बहु अपराधम्। मम दीर्घायुरेव महान् अपराधः। अत एव एतत् सर्वं द्रष्टव्यम् अभवत्। राजा स्वर्गे वर्तते, अहमत्र वर्ते। सीता वदति रुदन्तम् आर्यपुत्रं पुनरपि रोदयति तातः। प्रथममेव दशरथस्य मरणं ज्ञात्वा रामः सदा रोदिति। इदानीम् एवम् उक्त्वा तस्य रोदनम् अधिकं क्रियते। मैथिली एष पर्यवस्थापयामि आत्मानं सत्यम्। अहं मम राजत्वं विस्मृत्य सर्वदा रोदने एव रतः। पितुः मरणं ज्ञात्वा एवं रोदिमि। एतदयुक्तम्, अतः आत्मानं पर्यवस्थापयामि, दृढीकरोमि। वत्स लक्ष्मण,
आपस्तावत् तादृशसन्दर्भे अश्रूणि वर्तन्ते, अतः मुखमार्जनं कर्तव्यम्, आचमनं कर्तव्यम् इति कृत्वा आपस्तावत् यदा ज्ञापयेत्याद्यः इति जलम् आनेतुं लक्ष्मणः गच्छति। भरतः तत्र विघ्नं करोति। आर्य न खलु न्याय्यं क्रमेण शुश्रूषयिष्ये, मम अयम् अवसरः। जलम् आनेतुं लक्ष्मणः गच्छति, न न न, मयापि तव सेवा कर्तव्या, अहमेव जलम् आनयिष्यामि, क्रमेण शुश्रूषयिष्ये, अहमेव यास्यामि। कलशं गृहीत्वा निष्क्रम्य प्रविश्य इमा आपः। रामः आचामति, आचम्य वदति, मैथिली विषीद्यते खलु लक्ष्मणस्य व्यापारः। लक्ष्मणः एतावत्पर्यन्तं बहूनि कर्माणि करोति स्म, यद्यत् मम सेवायां कर्तव्यं तत्सर्वं करोति स्म, इदानीं तत् न्यूनी जातम्। भरतः तत्र भागम् इच्छति, अतः भरतः किञ्चित् करोति, अतः विषीद्यते खलु लक्ष्मणस्य व्यापारः। आर्यपुत्र, ननु एतेनापि शुश्रूषयितव्यः भवान्। सुष्ठु सुष्ठु खलु इह लक्ष्मणः शुश्रूषयतु, तत्रत्यः मां भरतः शुश्रूषयतु। भरतः यदि अयोध्यायां स्थित्वा राज्यं शास्ति, सा एव मम सेवा। अतः भरतः अयोध्यायां स्थित्वा मम शुश्रूषां करोतु, लक्ष्मणः अत्र अरण्ये मम सेवां करोतु। भरतः न अभ्युपगच्छति, न एतत् न युक्तं, प्रसीदत्वार्यः, इह स्थास्यामि देहेन तत्र स्थास्यामि कर्मणा, नाम्नैव भरतो भवतो राज्यं कृतरक्षं भविष्यति। माम् अयोध्यां गच्छ इति त्वया न वक्तव्यम्, अहम् अत्रैव तिष्ठामि, अत्र तिष्ठामि देहेन, तत्र तिष्ठामि कर्मणा। किं भोः, तादृशं राज्यं त्वम् अत्र तिष्ठसि इति उक्त्वा राज्यस्य पालनं कथं भवति? नाम्नैव भवतो राज्यं कृतरक्षं भविष्यति। तत्र कस्यापि राज्ञः अपेक्षा नास्ति, राम नाम तदेव राज्यं पालयिष्यति। तव भवतः नाम्ना एव कृतरक्षं भविष्यति राज्यम्, अतः तत्र चिन्ता नास्ति, अहम् अत्रैव स्थित्वा तव सेवां करोमि। वत्स, कैकेयी मातः मामैवम् एवं मा वदः, अस्मवदः। पितुर्नियोगादहमागतो वनं, न वत्सदर्पात् न भयात् न विभ्रमात्, कुलञ्चनः सत्यधनं ब्रवीमिते, कथं भवान् निजपथे प्रवर्तते। भासस्य नाटकेषु मातृनाम्ना सुतानाम् आह्वानम् अयमेव विशेषः। रामं प्रति, हे कौसल्या मातः, कौसल्या माता यशसः, तस्य संबोधनं हे कौसल्या मातः, हे सुमित्रा मातः, हे कैकेयी मातः इति। तथा अत्र कैकेयी मातः मामैवं पितुर्नियोगात् अहमागतो वनं। किमर्थम् अहम् अरण्यम् आगतः? पितुः नियोगात्, पितुः आज्ञां पुरस्कृत्य मया अरण्यं प्रति आगतम्। पितुर्नियोगात् अहमागतो वनं। वत्स, न दर्पात्, दर्पं दर्शयितुं रामः असमानः वनमपि गच्छति इति दर्पेण अहं नागतवान्। न भयात्, जनाः मां निन्दिष्यन्ति,
दशरथस्य वचनं रामेण न पालितम् इति निन्दिष्यन्ति इति भयात् अहं न आगतः, न विभ्रमात्। केचन जनाः किमर्थं पर्वतारोहणे प्रवृत्तोऽसि, किमर्थं वने गच्छसि इति पृच्छामः चेत् एवमेव विलासेन गच्छामि इति वदन्ति। तथा विभ्रमेण अहं नागतः, किन्तु पितुर्नियोगात् आगतः। पितुः वचनं सत्यं करणीयम् इत्येतदेव, अतः आगतः। कुलञ्चनः सत्यधनं, सूर्यकुलं रघुकुलं किमर्थं प्रसिद्धम् इति चेत् एतत् सत्यधनं, सत्यं धनं यस्य तत् सत्यधनम्। अस्माकं सुवर्णं न धनं, विशाला भूमिः न धनं, गावः न धनम्, अपि तु सत्यम् अस्माकं धनं। कुलञ्चनः सत्यधनं ब्रवीमि ते, कथं भवान् नीचपथे प्रवर्तते। पित्रा किमुक्तं, भरतः अत्र राजा भवतु, भरतस्य अभिषेकः भवतु इति उक्तवान्। अतः यदि भवान् अरण्ये स्थास्यति तर्हि अयं पन्थाः नीचः भवति, तथा न कर्तव्यम्। सुमन्त्रः अथ इदानीम् अभिषेकोदकं क्व तिष्ठतु, तस्य शिरसि अभिषेकोदकं पततु, यत्र मे मात्रा भीतं तत्रैव तावत् तिष्ठतु इति रामः सुलभरूपेण निरूपयति। मम मात्रा कैकेय्या अभिहितं खलु, भरतः अभिषिच्यताम् इति, तत्रैव अभिषेकोदकं पततु। प्रसीदत्वार्यः, प्रसन्नेन त्वया एतत् श्रोतव्यम्। आर्यान् अलमिदानीं व्रणे प्रहर्तुम्, मम मात्रा तादृशी प्रार्थना कृता इत्येव मम हृदये व्रणवेदना वर्तते। इदानीं पुनः भरते एव अभिषेकोदकं भवतु इति भवान् वदति चेत् इदानीं व्रणे लवणस्य निक्षेप इव। अलमिदानीं व्रणे प्रहर्तुम्, अयि सुगुणा अपि सुगुणा मम अपि तत्प्रसूतिः प्रसूतिः, स खलु निभृतधीमान् ते पिता मे पिता च, सुपुरुषा पुरुषाणां मातृदोषो न दोषो, भरत भरतम् आत्तं पश्यतामद्य तावत्। यथा त्वत्प्रसूतिः ममापि प्रसूतिः, यस्मिन् कुले त्वं जातः तत्र अहमपि जातः। स खलु निभृतधीमान् ते पिता मे पिता च, अहमपि तस्मादेव पितुः जातोऽस्मि। सुपुरुषः पुरुषाणां मातृदोषः न दोषः, पुरुषाणां पितृदोष एव दोषः न मातृदोषः। तस्मात् मम मातरि कैकेय्यां यः दोषः आसीत् तत् गणयित्वा भरते अभिषेकोदकं पततु, भरतः सिंहासनम् आरोहतु इत्युक्त्वा उक्त्वा एकैकेन वचनेन मां मा स्मतुदः। वरद भरतम् आर्तं पश्य तावत् यथावत्। आर्यपुत्र, अतिकरुणं मन्त्रयते भरतः, किमिदानीम् आर्यपुत्रेण चिन्त्यते। मन्त्रः भरतः किञ्चित् वदति, अतिकरुणं, तस्य नेत्रयोः अश्रूणि दृश्यन्ते, तस्य कण्ठः गद्गदः भवति, वक्तुमपि न शक्नोति। तथा अतिकरुणं मन्त्रयमाणस्य भरतस्य विषये अन्या चिन्ता का मैथिली। तं चिन्तयामि नृपतिं सुरलोकयातं
येनायम् आत्मज विशिष्ट गुणो न दृष्टः ईदृग्विधं गुणनिधिं समवाप्य लोके दिग्भो विधेर्यदि बलं पुरुषोत्तमेषु। मैथिली, अहं कस्यां चिन्तायां मग्नः इति पृच्छसि खलु। मम चिंता का इति चेत् भरतसदृशः पुत्रः यः मात्रा याचितं राज्यं लब्ध्वापि तस्मिन् राज्ये स्नेहं न दर्शयति, वाञ्छां न दर्शयति, अपितु ज्येष्ठस्य भ्रातुः कृते राज्यत्यागमपि कर्तुं लोके अदृष्टपूर्वं त्यागं करोति अयम्। एतादृशं पुत्रम् एवं कुर्वाणं पुत्रं मम पिता न दृष्टवान् खलु। मम पितुः विषये मम चिन्ता भवति। एतादृशं श्रेष्ठं पुत्रं प्रसूय तेन क्रियमाणम् एतादृशं त्यागं सः न दृष्टवान्। तं चिन्तयामि नृपतिं सुरलोकयातम्। अत्र सहनं येनायम् आत्मज विशिष्ट गुणः न दृष्टः। एतादृशः पुत्रः इति को वा गर्वं न वहति। सः न दृष्टः खलु, न दृष्टवान् इमं पुत्रम्। ईदृग्विधं गुणनिधिं समवाप्य लोके दिग्भो विधेत् यदि बलं पुरुषोत्तमेषु। एतादृशं पुत्रं प्रसूतवान् दशरथः, किन्तु विधेः बलेन तस्य पुत्रस्य एतादृशं श्रेष्ठं कार्यं द्रष्टुं न अशक्नोत्। सः स्वर्यातः। एवं विधेः बलम् एतादृशेषु महापुरुषेषु अपि प्रवर्तते। दिग्भो विधेर्यदि बलं पुरुषोत्तमेषु, एतादृशेषु पुरुषोत्तमेषु श्रेष्ठपुरुषेषु महानुभावेषु विधिः एवं करोति खलु। तस्मै अहं धिक्कारं वदामि। विधिं धिक् इति। दिग्भो विधेर्यदि बलं पुरुषोत्तमेषु। वत्सा, कैकेयी मातः, यत् सत्यं परितोषितोऽस्मि भवता निष्कल्मषात्मा भवान्। त्वद्वाक्यस्य वशानुगोऽस्मि भवतः ख्यातैर्गुणैर्निर्जितः। किन्त्वेतन् नृपतेर्वचस्तदनृतं कर्तुं न युक्तं त्वया। किञ्चोत्पाद्य भवद्विधं भवतु ते मिथ्याभिधायी पिता। हे भरत, भवान् निष्कल्मषात्मा। तव हृदयस्य कोणेपि राज्याशा नासीत्। त्वं सर्वथा पूर्णतया निष्कल्मषः। भवता अहं सत्यं परितोषितोऽस्मि। एतादृशः भ्राता मम वर्तते इति मम परितोषः। त्वद्वाक्यस्य वशानुगोऽस्मि। यथा त्वं वदसि तथैव कर्तव्यं। किमर्थमिति चेत् भवतः ख्यातैर्गुणैर्निर्जितः। त्वं मामपि स्वीयैः श्रेष्ठैः गुणैः जितवान्। तवैव जयः, अहम् अपजयं प्राप्नोमि गुणैः। किन्तु एतन् नृपतेर्वचस्तदनृतं कर्तुं न युक्तं त्वया। पितुः वचनं न पालितं पुत्रेण इति एतत् माप्नुते। चोत्पद्य भवद्विधं भवतु ते मिथ्याभिधायी पिता। भवादृशं पुत्रं प्राप्तवान् पिता मिथ्याभिधायी इति लोके कथ्यते चेत् किं युक्तं तत्। अतः एवं न वक्तव्यं। त्वया अयोध्या पालनीया।
तदा भरतः वदति यावद् भविष्यति भवन् नियमावसानं तावद् भवेयमिह ते नृपपादमूले। भवतः नियमावसानं 14 वर्षाणि वनवासः कर्तव्यः इति नियमः। तादृश नियम अवसानं यावत्, नियम समाप्तिं यावत् अहं तव पादमूले एव भविष्यामि। मैवं, रामः वदति मैवम्, एवं न कर्तव्यम्। नृपः स्वसुकृतैरनुयातु सिद्धिम्। दशरथः सत्यवचनरूपेण स्वर्गं गच्छतु। मे शापितो न परिरक्षसि चेत् स्वराज्यम्। राज्यम् अयोध्या राज्यं यदि न परिरक्षसि अहं मम उपरि शापं शपथं करोमि। मम अयं शपथः। कर्णाटकभाषायाम् आणे इति कथयन्ति। आणे इति शब्दः आज्ञा इत्यस्य तद्भव। इयं मम आज्ञा इति ನನಗೆ ಆಣೆ इति कर्णाटकभाषायां। तथा अहं शपथं करोमि त्वया राज्यं पालनीयम्, अयोध्या राज्यं पालनीयम्, अन्यथा मम शापः। हन्त अनुत्तरम् अभिहितम्। अस्य उत्तरं वक्तुं न शक्यते। मम उपरि शापः, मम उपरि शपथः इति रामः यदा वदति तदा किं वक्तुं शक्यते। भवतु, समयतस्ते राज्यं परिपालयामि। समयः कंडीशन् इति एकः समयः वर्तते। तादृश समयं भवान् अभ्युपगच्छति चेत्, अङ्गीकरोति चेत् ततः अहम् अयोध्यापालनं करिष्यामि। वत्स, कः समयः? मम हस्ते निक्षिप्तं तव राज्यं 14 वर्षान्ते प्रतिगृहीतुम् इच्छामि। इदं राज्यं तवैव मम हस्ते समर्पितं। 14 वर्षान्ते भवता पुनरागत्य स्वीकर्तव्यं। तथा स्वीकर्तुं भवान् अङ्गीकरिष्यति चेत् तावत्पर्यन्तं राज्यं पालयिष्यामि। एवमस्तु इति अभ्युपगच्छति रामः। आर्य तत् दृढीकर्तुं वदति, सुमन्त्रं प्रति आर्य श्रुतम्, आर्ये सीते श्रुतं, ताता श्रुतम् इति सर्वान् प्रति तत्र दृढीकरोति। वयमपि श्रोतारः, वयं सर्वे श्रुतवन्तः। रामः 14 वर्षान्ते पुनरागत्य स्वराज्यं स्वीकरिष्यति। आर्या, अन्यमपि वरं हर्तुमिच्छामि। एकः वरः त्वया दत्तः, द्वितीयः वरः दातव्यः। कृपया देहि। वत्स, किमिच्छसि? किं ददामि? किम् अहम् अनुष्ठास्यामि? पादोपभुक्ते तव पादुके मे एते प्रयच्छ प्रणताय मूर्ध्ना। यावत् भवान् एष्यति कार्यसिद्धिं तावत् भविष्यामि अनयोर्विधेयः। भ्रातः, अग्रज, मूर्ध्ना प्रणताय मह्यं, मूर्ध्ना शिरसा प्रणम्य याचमानाय मह्यं पादोपभुक्ते तव पादुके प्रयच्छ। यावत् भवान् एष्यति, तावत् भवान् 14 वर्षाणि पूरयित्वा आगमिष्यति, तावत् पर्यन्तम् अनयोः पादुकयोः अहं विधेयः भविष्यामि। ते पादुके एव अभिषेकं प्राप्स्यतः, ते पादुके एव राज्यं पालयिष्यतः। अहं तयोः विधेयः भूत्वा कार्यं करिष्यामि।
एतद्विषये भवता अनुमतिः दातव्या। रामः चिन्तयति, आहा भरत धन्योऽसि, त्वया एतादृशेन वचसा समस्तः अपि प्रपञ्चः क्रीतः। एतादृशं वचः अन्यः को वा वदेत्? सुचिरेणापि कालेन यशः किञ्चिन्मयार्जितम् अचिरेणैव कालेन भरतेनाद्य सञ्चितम्। दीर्घकालेन सुचिरेणापि कालेन मया अल्पं यशः अर्जितम्, अल्पा कीर्तिः प्राप्ता। भरतेन एकेनैव वचनेन ततः अधिका कीर्तिः लब्धा। सुचिरेणापि कालेन यशः किञ्चिन्मया अर्जितम् अचिरेणैव कालेन भरतेन अद्य सञ्चितम्। आर्यपुत्र, ननु दीयते खलु प्रथमयाचनं भरताय? प्रथमवारं भरतः किञ्चित् ययाचे, तद् ददासि खलु इति मैथिली रामं पृच्छति। तथास्तु वत्स, गृह्यताम् इति पादुके अर्पयति। अनुगृहीतोऽस्मि। गृहीत्वा आर्य, अत्र अभिषेकोदकम् आवर्जयितुम् इच्छामि। अत्रैव पादुकयोः उपर्येव अभिषेकोदकम् आवर्जयितुम् इच्छामि। रामः सुमन्त्रं प्रति वदति, ताता यदिष्टं भरतस्य तत्सर्वं क्रियताम् यदा ज्ञापयत्यायुष्मान्। भरतः आत्मगतं स्वस्मिन्नेव वदति, अन्तभोः श्रद्धेयस्वजनस्य पौररुचितो लोकस्य दृष्टिक्षमः स्वर्गस्थस्य नराधिपस्य दयितः शीलान्वितो सुतः भ्रातॄणां गुणशालिनां बहुमतः कीर्तेर् महत्भाजनं संवादेषु कथाश्रयो गुणवतां लब्धप्रियाणां प्रियः। इदानीम् अहं धन्यः जातः, मम जीवितं सार्थकं। किमर्थमिति चेत् स्वजनस्य श्रद्धेयः जातः, स्वकुलस्य जनानां श्रद्धापात्रम् अहं जातः। पौररुचितः, लोकस्य दृष्टिक्षमः। एतावत्पर्यन्तं मम मनसि चिन्ता आसीत्, लोकं द्रष्टुं, शिरः उन्नमय्य लोकं द्रष्टुं मम अधिकारः वर्तते वा न वा इति। इदानीं तादृशदृष्टिक्षमः अहं सञ्जातः। स्वर्गस्थस्य नराधिपस्य दयितः। एतां कथां श्रुत्वा स्वर्गे स्थितः दशरथः अपि मयि प्रीतिं दर्शयति। एतावत्पर्यन्तं मां सः द्वेष्टि स्म। दशरथः भरतं द्वेष्टि स्म। भरतस्य कृते रामः वनं गतः इति। किन्तु इदानीं भरतः कीदृशं त्यागं कृतवान् इति तस्यापि अहं प्रियः भविष्यामि। शीलान्वितोऽहं सुतः भ्रातॄणां गुणशालिनां बहुमतः कीर्तेर्महद्भाजनं मुख्यतया संवादेषु कथाश्रेयो गुणवताम्। गुणवतां सुजनानां वाचि संवादकाले एतादृशः भरतः श्रेष्ठः आसीत् इति स्थानं प्राप्स्यते। संवादेषु कथाश्रितौ गुणवतां लब्धप्रियाणां। रामः, वत्स कैकेयी माता, रामं राज्यं नाम मुहूर्तमपि न उपेक्षणीयम्। तस्मात् अद्यैव विजयाय प्रतिनिवर्तताम्।
सीता वदति हम अद्यैव गमिष्यति कुमारो भरतः, एवं शीघ्रं गमिष्यति वा? अलम् अतिस्नेहेन अद्यैव विजयाय प्रतिनिवर्ततां कुमारः। भरतः वदति आर्या अद्यैवाहं गमिष्यामि। आशावन्तः पुरे पौराः स्थास्यन्ति त्वद्दिदृक्षया तेषां प्रीतिं करिष्यामि त्वत्प्रसादस्य दर्शनेन। पुरे पौराः तत्र तिष्ठन्ति, रामः आगमिष्यति, भरतः रामं प्रत्यानेष्यति, रामं द्रक्ष्यामः इति आशावन्तः तिष्ठन्ति। किन्तु त्वत्प्रसादस्य पादुकारूपस्य प्रसादस्य दर्शनेन तान् अहं तोषयिष्यामि, तासां प्रीतिं करिष्यामि। आयुष्मन् मयेदानीं किं कर्तव्यं? ताता महाराजवत् परिपाल्यतां कुमारः। यथा दशरथः जीवितः भरतं परिपालितवान् स्यात् तथा त्वया इदानीं दशरथस्य स्थाने भरतः परिपालनीयः। यदि जीवामि तावत् प्रयतिष्ये। वत्सा कैकेयी मातः आरुह्यतां ममाग्रतोर्ता यथा ज्ञापयत्यादयः। मैथिली इतस्तावत् वत्सा लक्ष्मण इतस्तावत् आश्रमपदद्वारमात्रमपि भरतस्य अनुयात्रं भविष्यामः। यदा कश्चित् किञ्चित् कालं स्थित्वा गृहात् निवर्तते तदा किञ्चित् दूरम् अनुयात्रा कर्तव्या गृहस्थैः इति नियमः वर्तते। तथा आश्रमद्वारं यावत् अनुयात्रिकाः भविष्यामः इति रामः वदति। तथैव भरतः प्रतिष्ठते इति चतुर्थाङ्कः अत्र श्रावितः। अस्य नाटकस्य 4 अन्येपि अङ्काः सन्ति। यथा समयं तद्विषये वयं श्रोष्यामः।